नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पितमातृतामुखं वृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्था खण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। पंचमं मिथ्यात्वलक्षणं किञ्चिदुपक्रम्य किञ्चिदुक्तं ह्यः। अद्य तु अनुवर्तनं कर्तव्यम्। सद्विविक्तत्वं वा मिथ्यात्वं, सत्वं च प्रमाणसिद्धत्वम् इति। सत्वं च प्रमाणसिद्धत्वम् इति किमर्थम् उक्तम् इत्युक्ते प्रथममिथ्यात्वलक्षणापेक्षया वैलक्षण्यं निरूपयितुं। प्रथममिथ्यात्वलक्षणे कालत्रय अबाध्यत्वरूपं सत्वं निविष्टम्, अत्र तु प्रमाणसिद्धत्वरूपं सत्वम्। अनेन लक्षणेन इत्युक्ते प्रमाणसिद्धत्वरूपसत्वं निवेश्य यदा मिथ्यात्वलक्षणं वक्तव्यं तर्हि कथं भवति लक्षणं? प्रमाणसिद्धभिन्नत्वं मिथ्यात्वम् इति भवति। सद्विविक्तत्वं मिथ्यात्वं, सत्वं च प्रमाणसिद्धत्वं। तर्हि सत् नाम किं? प्रमाणसिद्धं। सद्विविक्तत्वं नाम प्रमाणसिद्धभिन्नत्वं। प्रमाणसिद्धभिन्नत्वमेव मिथ्यात्वम् इत्युक्तं भवति। इदं स्वरूपं यदा प्रपञ्चे साध्यते तदा स्वप्नप्रपञ्चस्य स्वाप्नप्रपञ्चो नाम स्वप्ने दृश्यमानः प्रपञ्चः, तस्य यथा मिथ्यात्वं तथा जाग्रत्प्रपञ्चस्यापि मिथ्यात्वं सिद्ध्यति इति आशयः। स्वाप्नप्रपञ्चे हि प्रमाणसिद्धत्वं नास्ति, न हि प्रमाणेन स्वाप्नप्रपञ्चः प्रतीयते। आत्मनि चैवं विचित्राश्च हि इति सूत्रकारः उक्तवान्। आत्मनि अविद्यया अनेके पदार्थाः दृश्यन्ते स्वप्नदशायां, तत्सर्वं मिथ्यैव इति निश्चितम्। मायामात्रं तु कार्त्स्न्येन अनभिव्यक्तस्वरूपत्वात् इति च सन्ध्याधिकरणे उक्तम् स्वप्नविषये। एवञ्च स्वाप्नस्य प्रपञ्चस्य प्रमाणसिद्धभिन्नत्वम् अस्ति, मिथ्यात्वं च अस्ति। दृश्यत्वम् अस्ति, प्रमाणसिद्धभिन्नत्वरूपं मिथ्यात्वं च अस्ति। तद्वदेव जाग्रत्प्रपञ्चस्यापि प्रमाणसिद्धभिन्नत्वं न सिद्धं, किन्तु साध्यते। सम्यक् ज्ञातव्यं, सिद्धसाधनम् अत्र नास्ति। यतोहि पूर्वपक्षी जाग्रत्प्रपञ्चोऽपि प्रमाणसिद्धः इत्येव मन्यते। चक्षुरादिप्रमाणेन सिद्ध एव अयं प्रपञ्चः, तस्मात् प्रमाणसिद्धत्वमेव परमते स्थितं, न तु प्रमाणसिद्धभिन्नत्वम्। अनेन तु अनुमानेन वयं किं कुर्मः इत्युक्ते प्रमाणसिद्धभिन्नत्वं साधयिष्यामः। तस्मिन् साध्यमाने प्रपञ्चस्य मिथ्यात्वं सिद्ध्यति इति आशयः। अत्र आशयस्तु स्पष्टीकर्तव्यः। इतोपि किम् अद्वैती इदानीम् उपपादयितुम् इच्छति? प्रमाणसिद्धं न इदं
जगत् प्रमाणसिद्धं न इत्युक्ते कथं सिद्धं तर्हि इति वक्तव्यं। चक्षुरादि प्रमाणेन किमपि न दृश्यते वा, अनुमानेन किमपि न अनुमीयते वा इति पृष्टे सर्वैरपि प्रमाणैः किमपि किमपि ज्ञायते एव, तच्च निश्चयात्मकं ज्ञानमेव जायते। तर्हि प्रमाणसिद्धत्वं नास्ति इति कथं साधयितुं शक्यते, विरुद्धमिदम् आपतेत् इत्युक्ते तथा न। अत्र आशयविशेषः अस्ति। प्रमाणसिद्धमेव खलु इदम् इति पूर्वपक्षी पृच्छति। इदमपि प्रमाणसिद्धमेव न इति कथनस्य कः आशयः इत्युक्ते उच्यते प्रमाणत्वञ्च दोष असहकृतज्ञानकरणत्वम्। प्रमाणत्वञ्च दोष असहकृतज्ञानकरणत्वम् इदं च लोकसिद्धमेव। प्रमाणम् इति किमुच्यते लोके? दोष असहकृतं यत् ज्ञानकरणं तदेव प्रमाणम् इत्युच्यते। शुक्तिरूप्यं प्रमाणेन दृष्टम् इति नोच्यते। यद्यपि तत्र चक्षुर्व्यापारः अस्ति, शुक्तिरूप्ये चक्षुर्व्यापारो नास्ति, परन्तु शुक्तिरूप्यभ्रमस्थले अधिष्ठानेन सह चक्षुर्व्यापार सन्निकर्षस्तु अस्ति एव। परन्तु इदं चक्षुः दोषसहकृतं चक्षुः, दोषोऽपि तत्र सहकारी कारणमस्ति। दोषो नाम कः? अन्ततो गत्वा दूरत्वं, दूरे विद्यमानं सम्यक् न दृश्यते, अन्यथा दृश्यते कदाचित्। दूरे विद्यमानो वृक्षः स्वल्पः दृश्यते, दूरे विद्यमानः चन्द्रः अल्पपरिमाणः दृश्यते, चन्द्रसूर्यादिः अल्पपरिमाणः दृश्यते। एवञ्च दूरत्वं दोषः, मन्दान्धकारः दोषः, सादृश्यं दोषः। एवं रूपेण दोषाः अनेके वर्तन्ते भ्रमहेतुभूताः। तादृशेन दोषसहकृतेन चक्षुषा यदा दृश्यते तदा अन्यथैव दृश्यते इति लोके प्रसिद्धम्। एवञ्च सम्यक् दृष्टम् इति कदा व्यवहारः? यदा दोषो न वर्तते तदानीं। सहकारीभूतः दोषो यदा न भवति, प्रत्यक्षस्य केचन दोषाः सम्भाव्यन्ते, अनुमानस्य दोषाः सम्भाव्यन्ते, हेत्वाभासादयः। एवं रीत्या सर्वत्र शाब्दबोधस्य दोषाः भवन्ति, शक्तिभ्रमादयः। दोषरहिततया यदा प्रमाणं प्रवर्तते तदा तत् दोष असहकृतज्ञानकरणं भवति। ज्ञानकरणम् इत्युक्ते प्रमाणं, तच्च यदा दोष असहकृतं भवति तर्हि दोष असहकृतज्ञानकरणत्वरूपं प्रमाणत्वं तत्र अस्ति। एवञ्च प्रमाणत्वं नाम दोष असहकृतज्ञानकरणत्वम् अत्र विवक्षितम्। अत्र विवक्षितं नाम इदं पारिभाषिकं किमपि न, लोके एवमेव व्यवहारः। तेन स्वप्नादिवत् प्रमाणसिद्धभिन्नत्वेन मिथ्यात्वं सिद्ध्यति इति। स्वप्नवत्, स्वप्नस्य यथा प्रमाणसिद्धभिन्नत्वम् अस्ति तथा प्रपञ्चस्यापि सिद्ध्यति इति। पुनः पूर्वपक्षिणः प्रश्नस्य उत्तरं न आगतम्। इदमपि प्रमाणसिद्धं खलु इति। चक्षुरादिना न दृश्यते वा, अनुमानेन नानुमीयते वा इत्युक्ते सर्वम् अस्ति, चक्षुषा एव दृश्यते मया प्रपञ्चः। अनुमानेनैव अनेके विषयाः अनुमीयन्ते प्रपञ्चे विद्यमानाः। एवं रीत्या सर्वैः प्रमाणैः प्रपञ्चे ये व्यापाराः क्रियन्ते ते सर्वे अस्माभिः स्वीक्रियन्ते, प्रपञ्चज्ञानं च अस्माभिः सम्पाद्यते, तदनुसारेणैव संसारः प्रवर्तते। कथं तर्हि प्रमाणसिद्धभिन्नत्वम् इत्युक्ते चक्षुषा न दृश्यते इति न वदामः, परन्तु इदं चक्षुः दोष असहकृतज्ञानकरणं न इति वदामः। दोष असहकृतं ज्ञानकरणं न। प्रपञ्चे घटादिग्राहकं चक्षुः दोषसहकारेणैव घटादिकं गृह्णाति। घटादिकं न गृह्णाति इति न, अवश्यं गृह्णात्येव, परन्तु दोषसहकारेणैव गृह्णाति। धूमेन हेतुना वह्निरनुमीयते, तत्र कः दोषः? हेत्वाभासः कोऽपि नास्ति खलु, हेत्वाभासो मास्तु। धूमरूपो हेतुः वह्निं गृह्णात्येव, नियमेन गृह्णाति, अनुमिनोति, अनुमापयति। तथापि दोषसहकारेणैव अनुमापयति इति वयं साधयिष्यामः इति।
इदं लोकसिद्धं न, लोकसिद्धं नोच्यते। लोकसिद्धं चेत् सिद्धसाधनं खलु भवति। साधयिष्यामः इति। कथं एतत् साधयितुं शक्यते? कः तत्र दोषः सम्भाव्यते? इदानीं मया अत्र पुरतः विद्यमानं पुस्तकं सम्यक् दृश्यते। कः अत्र चक्षुषि दोषः? न कोऽपि दोषः अस्ति। मया दृश्यते न सर्वैरपि दृश्यते। एवमेव धूमेन वह्निनुमानस्थले कः दोषः अनुमानस्य? कोऽपि दोषो नास्ति। कथं तर्हि दोषसहकृतम् इदं प्रमाणम् इत्युच्यते? इत्युक्ते किमपि नास्ति। दोषो दोषो नाम लोकप्रसिद्धाः दोषाः न अत्र विवक्षिताः। तत्र तत्र प्रकीर्त्यमानाः दोषाः केचन भवन्ति। इदानीं प्रत्यक्षस्यैव केचन दोषाः अतिसूक्ष्म्यात्, अतिसौक्ष्म्यात्, अतिदूरात्, सामीप्यात्, इन्द्रियघातात्, मनोनवस्थानात्, एवं रीत्या सांख्यकारिकायां प्रत्यक्षदोषाः केचन उक्ताः। व्यवधानात्, समानाभिहारात्, सौक्ष्म्यात् अनेके दोषाः उक्ताः। ते दोषाः अत्र सहकारिणः भवन्ति इति मया नोच्यते। एवमेव धूमेन वह्निनुमानस्थले कोऽपि हेत्वाभासः वर्तते इति मया नोच्यते। एवञ्च प्रत्यक्षस्य क्लुप्ताः केचन दोषाः, अनुमानस्य क्लुप्ताः केचन दोषाः, ते दोषाः तत्र न मा सन्तु नाम। सर्वसाधारणीभूतः कश्चन दोषो वर्तते अविद्या। अविद्यारूपदोषं दोषसहकारं विना किञ्चित् प्रमाणं प्रवर्तते इति अद्वैतसिद्धान्ते स्वीक्रियते वा? न स्वीक्रियते। अविद्यावद् विषयाण्येव प्रत्यक्षादीनि प्रमाणानि शास्त्राणि चेति इति भाष्यकारैः स्पष्टमुक्तम् अध्यासभाष्ये। एवञ्च अविद्यारूपसह दोषसहकारं विना न किमपि प्रमाणं न किमपि दृश्ये न कस्मिंश्चिदपि दृश्ये प्रवर्तते इत्यत्र नास्ति सन्देहः। केवलं ब्रह्मणि तत्त्वमस्यादिवाक्यं यदा प्रवर्तते तत्र अविद्यायाः दोषत्वं नास्ति। अंतःकरणवृत्तिः अखण्डाकारवृत्तिः ब्रह्मविषयिणी अखण्डाकारवृत्तिर्जायते तत्त्वमस्यादिवाक्येन। वाक्यात् ब्रह्मविषयिणी अखण्डाकारवृत्तिः, इयं वृत्तिः ब्रह्मविषयी करोति। इदम् एकं ज्ञानं ब्रह्मज्ञानम् इत्युच्यते। इदम् एकमेव ज्ञानम् अविद्यारूपदोषसहकारं विना जायते। अन्यत् सर्वमपि ज्ञानं प्रपञ्चे जायमानं ज्ञानम् अविद्यारूपदोषं दोषसहकारेणैव जायते। अविद्यारूपो दोषः सामान्यदोषः, यथा सामान्योपादानम् इत्युच्यते खलु अविद्या, तद्वदेव दोषत्वेन अपि रूपेण अविद्यायाः परिगणनं कर्तुं शक्यते। अविद्यारूपः सामान्यदोषः सर्वत्र प्रमाणेषु सहकारं करोति, अत एव प्रपञ्चो दृश्यते इति स्थितिः। तस्मात् अविद्यारूपदोषसहकारं विना किञ्चित् प्रमाणं प्रवर्तते इत्युक्ते तत् किं प्रमाणं प्रवर्तते? ब्रह्मग्राहकं ब्रह्मविषयकवृत्तिजनकं यत् प्रमाणं तत्त्वमस्यादि वाक्यं, सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यं। ब्रह्मगोचरं यद्वाक्यं शुद्धं ब्रह्म बोधयति तदेव वाक्यं तादृशमस्ति। किं? दोष असहकृतज्ञानकरणं। दोष असहकृतं यत् ज्ञानकरणं नाम अनया दृष्ट्या यदा विचार्यते तर्हि तदेकमेव अस्ति इत्यभिप्रायः। तत्र तदुपरि युष्माभिः प्रष्टव्यं, तत्त्वमस्यादिवाक्येन ब्रह्मज्ञाने जननीये तत्र अविद्यायाः अपेक्षा नास्ति वा इति शङ्का भवति। अस्ति खलु? कथमस्ति? कथमस्ति इत्युक्ते अन्तःकरणवृत्तिरेव अंतःकरणस्य परिणामः। अंतःकरणम् इत्येतद् अविद्यायाः परिणामः। तस्मात् अविद्यायाः तत्र सम्बन्धो नास्ति वा? अस्ति किल इति शङ्का। तत्र समाधानम् अस्ति। अविद्यायाः उपयोगः, परन्तु कथम् उपयोगः? उपादानत्वेन उपयोगः, न तु दोषत्वेन। अविद्या तत्र अंतःकरणस्य उपादानं भवेत्। अंतःकरणवृत्तेरपि परम्परया उपादानं भवेत्। दोषविधया कारणत्वं नाम अन्यदेव। दोषविधया कारणत्वं तत्र नाङ्गीक्रियते। अन्यत्र सर्वत्र दोषविधया कारणत्वम् अविद्यायाः कारणत्वम् अङ्गीक्रियते। एवञ्च अन्यत्र सर्वत्र अन्तःकरणवृत्तौ
प्रमाणेन यदा किञ्चित् किञ्चित् ज्ञानं जायते तत्र अन्तःकरणवृत्तिः अन्ततो गत्वा अविद्या मूलाविद्या परिणाम एव परम्परया तत्र अविद्यायाः स्थानद्वयं रोल् इत्युच्यते खलु द्विधा रोल् अस्ति किम् उपादानत्वेन दोषत्वेन च उपादानत्वेनापि तत्र अविद्यायाः उपयोगः अस्ति दोषत्वेन च अस्ति ब्रह्मज्ञानस्थले तु केवलम् उपादानत्वेनैव अविद्यायाः उपयोगः न तु दोषत्वेन तदा तदुपरि प्रष्टव्यं तत् कथं भवता स्वातन्त्र्येण एवं कल्प्यते भवानेव एवं सङ्कल्पं करोति दोषत्वेन कारणत्वं मास्तु किं नियामकम् इति पृष्टे इदमेव नियामकम् अस्माभिः तत्र ज्ञानजनके करणे दोषः सहकारः अस्ति न वा इति कथं परीक्ष्यते इदानीं शुक्तौ इदं रूप्यम् इति भ्रमात्मकं ज्ञानं जातं यदा इदं रूप्यम् इति भ्रमात्मकं ज्ञानम् अनुवर्तते तदा मम चक्षुषि कश्चित् दोषो वर्तते इति बुद्धिर्भवति वा न भवति अहं सम्यक् पश्यामि रजतम् इत्येव सः मन्यते परन्तु यदा बाध्यते तदा जानाति इदं ज्ञानं बाधितं तर्हि मया एतावत्पर्यन्तं दृष्टमासीत् खलु सत्यं दृष्टं परन्तु दोषसहकृतेन चक्षुषा दृष्टम् एवं खलु कल्पनीयम् एवञ्च ज्ञानजनके प्रमाणे दोषसहकारः अस्ति वा न वा इति कथं चिन्तनीयम् इति पृष्टे ज्ञानं प्रमाणेन जायमानं ज्ञानं बाधितार्थकं वा न वा इति परीक्षणीयम् यदि प्रमाणेन जायमानं ज्ञानं बाधितार्थकम् इत्यत्र किञ्चित् प्रमाणमस्ति बाधकज्ञानं वा किञ्चित् अस्ति बाधकम् अपेक्षते खलु बाधकं विना इदं ज्ञानं बाधितम् इति कथं वक्तुं शक्यते एवञ्च बाधकज्ञानेन इदं ज्ञानम् अप्रमा इति यदा निश्चीयते पूर्वज्ञानम् अप्रमा इति यदा निश्चीयते तदा अस्माभिः इदमपि निश्चीयते तत् ज्ञानजनकं यत् प्रमाणं तत् दोषसहकृतमासीत् स्पष्टम् एवञ्च ब्रह्मज्ञानविषये यदा पर्यालोचयामः तदा ब्रह्मज्ञानं नाम अखण्डाकारवृत्तिः तस्याः वृत्तेः विषये कः ब्रह्मैव तस्य बाधकं किञ्चित् प्रमाणमस्ति वा अखण्डाकारवृत्तेः ब्रह्मज्ञानस्य बाधकं किञ्चित् अस्ति वा केनचित् प्रमाणेन तस्य बाधकं सम्भाव्यते वा न केनचित् प्रमाणेन बाधकं सम्भाव्यते ब्रह्मज्ञानं बाध्यते इति केनापि वेदान्तिना न वक्तुं शक्यते ब्रह्मज्ञानम् इत्युक्ते तत् कीदृशं वा भवतु तव मते मम मते अन्यादृशं भवतु ब्रह्मज्ञानं बाध्यते वा इति प्रष्टव्यं पूर्वपक्षिणः सकाशे न ब्रह्मज्ञानं न बाध्यते तत् सः अवश्यम् अङ्गीकरोति ब्रह्मज्ञानं बाधितार्थकम् अवश्यं न भवति तर्हि तदेकं मम लब्धं ब्रह्मज्ञानं बाधितार्थकं न भवति खलु तर्हि ब्रह्मज्ञानस्य जनकं यत् प्रमाणं तत्त्वमस्यादिवाक्यं तस्य वाक्यस्य वाक्यप्रमाणस्य दोषसहकारो नास्ति कुतः दोषसहकारः अस्ति इत्यत्र प्रमाणं नास्ति दोषसहकारः अस्ति इत्यत्र किं प्रमाणं प्रमाणेन जायमानं ज्ञानं बाधितार्थकं चेत् तज्जनकं प्रमाणं दोषसहकृतम् इति वक्तव्यं ज्ञाने बाधितार्थकत्वं नास्ति चेत् तज्जनके प्रमाणे दोषसहकृतत्वं कल्पयितुं न शक्यते इति कृत्वा ब्रह्मज्ञानमेकम् अविद्यारूपदोषसहकारं विनैव जायते इत्युक्ते अविद्या तत्र उपयुज्यते परन्तु दोषत्वेन रूपेण नोपयुज्यते इति वयं धैर्येण कल्पयितुं शक्नुमः ब्रह्मज्ञानम् इदम् एकं मुक्त्वा एकं विहाय अन्यत् सर्वमपि ज्ञानं बाधितार्थकम् इत्यत्र श्रुतिं प्रदर्शयितुं शक्नुमः सांसारिकं ज्ञानम् इति कृत्वा तस्मात् तत्र सर्वत्र अबाधितार्थकत्वे प्रमाणं नास्ति बाधितार्थकत्वे च प्रमाणं वयं प्रदर्शयिष्यामः तस्मात् अन्यत् सर्वमपि ज्ञानं बाधितार्थकम् इति कृत्वा तत्र अविद्यायाः दोषसह तत् ज्ञानजनके प्रमाणे अविद्या दोषत्वेन दोषविधया उपयुज्यते इति कल्पयितुं शक्यते एतत् सर्वं मनसि निधाय इदं मिथ्यात्वलक्षणं विरचितमस्ति प्रमाणत्वं च दोषासहकृतज्ञानकरणत्वं तेन स्वप्नादिवत् प्रमाणसिद्धभिन्नत्वेन मिथ्यात्वं सिद्ध्यति इति स्वप्ने निद्रारूपदोषोपप्लवेन स्वप्नो जायते तर्हि तत्र दोषसहकृतं भवति स्वप्नग्राहकं प्रमाणं
प्रमाणं नाम तत्र साक्षी एव, अन्यत् किमपि नास्ति। चक्षुरादि इन्द्रियं तत्र नोपयुज्यते। तत्र प्रमाणसिद्धभिन्नत्वं वर्तते। स्वप्नज्ञाने स्वाप्निके पदार्थे प्रमाणसिद्धभिन्नत्वं वर्तते। तद्वत् प्रपञ्चेपि साधयिष्यते, तस्मात् प्रपञ्चस्यापि मिथ्यात्वसिद्धिः स्वप्नवत् इत्युक्तम्। एवञ्च किं जातं, सद्विविक्तत्वं मिथ्यात्वम् इत्युक्त्वा सत्त्वं च प्रमाणसिद्धत्वम् इत्युक्तम्। प्रमाणत्वं च दोषासहकृतज्ञानकरणत्वम् इत्युक्तम्। एवञ्च पर्यवसितं लक्षणं किम् आगतं, दोषासहकृतज्ञानकरणजन्यज्ञानविषयभिन्नत्वम् इति आगतम्। पुनः वदामि, दोषासहकृतज्ञानकरणजन्यज्ञानविषयभिन्नत्वं मिथ्यात्वम् इति। दोषासहकृतं यत् ज्ञानकरणं, समन्वयं कुर्मः। पश्यतु, दोषासहकृतं यत् ज्ञानकरणम् इत्युक्ते इदानीं विवृतरीत्या महावाक्यम् एकमेव, दोषासहकृतं ज्ञानकरणम्, अन्यत् सर्वं दोषसहकृतमेव। ब्रह्मग्राहकं महावाक्यं, तदेकं दोष असहकृतज्ञानकरणम् इति इदानीं सिद्धमस्ति। तर्हि दोषासहकृतज्ञानकरणं तत्त्वमस्यादि महावाक्यं, तज्जन्यं यत् ज्ञानं ब्रह्मज्ञानं, तद्विषयः ब्रह्म, तद्भिन्नत्वम् अन्यत्र सर्वत्र आगतम्। एवञ्च दोषासहकृतज्ञानकरणजन्यज्ञानविषयभिन्नत्वं, ज्ञानविषयः इत्युक्ते ब्रह्म, तद्भिन्नत्वं मिथ्यात्वम् इति आगतम् इति। प्रपञ्चे समन्वयो भवति, शुक्तिरूप्यादावपि समन्वयो भवति, दृष्टान्ते समन्वयो भवति। प्रपञ्चे समन्वयो भवति इत्युक्ते साध्यते इति। प्रमाणसिद्धत्वं च अबाध्यत्वव्याप्यम् इत्यन्यत् इति। प्रमाणसिद्धत्वं च अबाध्यत्वव्याप्यम् इत्यन्यत्। इयं पङ्क्तिः किमर्थम् आगता इत्युक्ते, कश्चित् पृच्छति, भवता इदानीं प्रथममिथ्यात्वलक्षणापेक्षया वैलक्षण्यं सम्पादयितुं सत्त्वं नाम प्रमाणसिद्धत्वम् इत्युक्तम्। प्रमाणसिद्धत्वम् इत्युक्ते अबाध्यत्वम् इत्येव खलु आयाति। प्रमाणसिद्धत्वम् इत्युक्ते अबाध्यत्वम् इत्येव खलु आयाति। यत् प्रमाणसिद्धं तद् अबाध्यं भवति। तर्हि प्रमाणसिद्धत्वम् अबाध्यत्वम् इत्येव खलु इत्युक्ते न, तथा न। यदि प्रमाणसिद्धत्वम् अबाध्यत्वम् इति एक एव धर्मः, तर्हि अबाध्यत्वरूपं सत्त्वं प्रथमलक्षणे निविष्टम्। इदानीं प्रमाणसिद्धत्वम् इत्युच्यते। प्रमाणसिद्धत्वं नाम अबाध्यत्वमेव चेत् वैलक्षण्यं न लब्धम्। वैलक्षण्यं नास्ति किल इति पृच्छन्तं पूर्वपक्षिणं प्रतिवदति। तथा न, प्रमाणसिद्धत्वं नाम अबाध्यत्वं न, किन्तु अबाध्यत्वव्याप्यो धर्मः। अबाध्यत्वं नाम व्यापको धर्मः, प्रमाणसिद्धत्वम् अबाध्यत्वव्याप्यः कश्चन अन्यः धर्मः। द्रव्यत्वं पृथिवीत्वम् इति वद् भविष्यति। द्रव्यत्वमेव पृथिवीत्वम् इति कोऽपि न वदति। पृथिवीत्वं द्रव्यत्वव्याप्यं, तस्मात् पृथिवी इति कृत्वा द्रव्यत्वापेक्षया अन्यदेव खलु, अन्य एव धर्मः। तद्वत् प्रमाणसिद्धत्वम् अबाध्यत्वव्याप्यम् इति कृत्वा अन्यत् अबाध्यत्वापेक्षया भिन्न एव धर्मः। तस्मात् किमस्ति, पूर्ववैलक्षण्यं तु लभ्यते इति। अत्रापि असति निर्धर्मके ब्रह्मणि चातिव्याप्तिवारणाय सत्त्वेन प्रतीयमानत्वं विशेषणं देयम्, तयोः सत्त्वप्रकारकप्रतीतिविषयत्वाभावात्। अत्रापि असति निर्धर्मके ब्रह्मणि च अतिव्याप्तिवारणाय सत्त्वेन प्रतीयमानत्वं विशेषणं देयम् इति। इदं किमुच्यते इति इदानीं शङ्का भवति। असति अतिव्याप्तिवारणाय इति सम्यक्, तद् वयम् अवगच्छामः। असति प्रमाणसिद्धभिन्नत्वम् अस्ति। प्रमाणसिद्धभिन्नत्वं मिथ्यात्वम् इत्युक्तम्। सत्त्वं च प्रमाणसिद्धत्वं, सद्विविक्तत्वं प्रमाणसिद्धभिन्नत्वं। प्रमाणसिद्धभिन्नत्वम् असति वर्तते। असत् शशशृङ्गं न प्रमाणसिद्धं, तर्हि प्रमाणसिद्धभिन्नत्वम् अस्ति, तत्र अतिव्याप्तिः। तद्वारणाय सत्त्वेन प्रतीयमानत्वं निवेशनीयं, प्रसिद्धं, सर्वत्र अनुसृता रीतिः। तत्र क्लेशो नास्ति। परन्तु निर्धर्मके ब्रह्मणि च अतिव्याप्तिवारणाय इत्यस्ति। निर्धर्मके ब्रह्मणि इदानीम् अतिव्याप्तिः कथं देया इति प्रष्टव्यं। यदि अतिव्याप्तिः तत्र आनीयते तर्हि पूर्वोक्तं सर्वं त्यक्तव्यं भविष्यति।
यतोहि निर्धर्मकं ब्रह्म इत्युक्ते तत्त्वमस्यादिवाक्येन बोध्यमानं ब्रह्म इत्यर्थः। तदेव खलु इदानीं प्रमाणसिद्धम् इत्युक्तं। ब्रह्मैव एकं प्रमाणसिद्धमस्ति। तत्त्वमस्यादिवाक्येन तत्त्वमस्यादिदोषासहकृतज्ञानकरणं तत्त्वमस्यादिवाक्यं तज्जन्यज्ञानविषयः ब्रह्म तद्भिन्नत्वं मिथ्यात्वम् इति उक्तमासीत्। तर्हि ब्रह्मण एव एकस्य प्रमाणसिद्धत्वम् अन्यस्य सर्वस्यापि प्रमाणसिद्धत्वं नास्ति इत्येव खलु अभिप्रायः उक्तः। प्रमाणत्वं च दोषासहकृतज्ञानकरणत्वं। तर्हि ब्रह्मैव एकं दोषासहकृतज्ञानकरणेन ज्ञायमानं भवति। तस्मात् दोषासहकृतज्ञानकरणजन्यज्ञानविषयत्वं ब्रह्मण्येव अस्ति। ब्रह्मण्येव अस्ति। तर्हि ब्रह्मणि कथं प्रमाणसिद्धत्वमेव अस्ति, प्रमाणसिद्धभिन्नत्वं नास्ति, कथम् अतिव्याप्तिः आपाद्यते इत्युक्ते अत्र अभिप्रायविशेषः अस्ति। भामतीकाररीत्या किञ्चित् चिन्तनीयम् इति। भामतीकारमतं किञ्चित् प्रसिद्धं वर्तते। वाचस्पतिमिश्राणां मते निर्धर्मकं ब्रह्म वृत्तेर्विषय एव न इति तेषां मतं। तत्त्वमस्यादिवाक्येन जायमानं ज्ञानम् इत्युक्ते तस्य ज्ञानस्य विषयः निर्धर्मकं ब्रह्म न भवति। यतोहि तत्र ज्ञानविषयत्वं रूपधर्मः आगतः। ज्ञानविषयत्वरूपधर्मः निर्धर्मके ब्रह्मणि न अङ्गीक्रियते इति तेषां पक्षः। यतः यत्तद् अद्रेश्यम् इत्यादि श्रुतेः तेषां मतम् अग्रे निरूपयिष्यते, दृश्यत्वहेतुविचारे आगमिष्यति, तदा एव इदं स्पष्टीभवति। तथापि सामान्यतः इदानीं वदामि। एवञ्च निर्धर्मकं ब्रह्म ज्ञानस्य विषयो न, कस्यापि ज्ञानस्य विषयो न, तत्त्वमस्यादिवाक्येन जायमानस्य ज्ञानस्यापि विषयो न। तत्त्वमस्यादिवाक्येन जायमानस्य ज्ञानस्य कः तर्हि विषयः इत्युक्ते उपहितं ब्रह्म इति तैः उच्यते। तेषां पक्षस्तु पश्चात् वक्ष्यते। इदानीम् एतावत् अत्र पङ्क्तियोजनाय यावदपेक्षते तावन्मात्रं वदामि। वाचस्पतिमिश्राणां मते ब्रह्म ज्ञानस्य विषयो न भवति, निर्धर्मकं ब्रह्म। तर्हि किं जातं? प्रमाणसिद्धत्वं तत्त्वमस्यादि प्रमाणजन्यज्ञानविषयत्वं कुत्र नास्ति? निर्धर्मके ब्रह्मणि नास्ति, तेषां पक्षानुसारं नास्ति। तर्हि प्रमाणसिद्धभिन्नत्वम् आगतं निर्धर्मके ब्रह्मणि। इदानीं पूर्वं बहुवारम् अस्माभिः परिहारः निर्दिष्टः, तद्वदत्र परिहर्तुं शक्यते वा इति यत्नः कर्तव्यः। कथं परिहारः? निर्धर्मके ब्रह्मणि प्रमाणसिद्धभिन्नत्वमपि न भवति खलु इति। भिन्नत्वं कश्चन धर्मः। यदि ज्ञानविषयत्वं तत्र नास्ति तर्हि भिन्नत्वमपि न भवति। कथं तर्हि अतिव्याप्त्यापादनम्? एवं रूपेण अनेकत्र परिहारः कृतः खलु। तद् तत्र सुलभः परिहारः इति चेत् तथा न। वाचस्पतिमिश्रैः किमुक्तं? ज्ञानविषयत्वं नाङ्गीक्रियते इत्येव, भिन्नत्वं तु भवेत्। एवं रीत्या स्थितिरस्ति। ज्ञानविषयत्वं नाङ्गीक्रियते, यतः श्रुतौ तथा उक्तं। ब्रह्मज्ञानस्य विषयो न, यस्यामतं तस्य मतम् इत्यादि श्रुतिर्वर्तते। तदनुसारेण तैः कश्चन सिद्धान्तः कृतः अस्ति। तेषां सिद्धान्तः किञ्चित् दुरूहः अस्ति, तच्च दृश्यत्वहेतुनिरूपणे वक्ष्यते इति च मया उक्तमस्ति। एतावदिदानीं चिन्तयन्तु। निर्धर्मके ब्रह्मणि ज्ञानविषयत्वं नाङ्गीक्रियते, तर्हि प्रमाणसिद्धभिन्नत्वं मिथ्यात्वलक्षणं निर्धर्मके ब्रह्मणि आगतं, तस्मात् अतिव्याप्तिः। तद्वारणाय सत्त्वेन प्रतीयमानत्वम् इति निवेशनीयम् इति। एतत् निवेशनेन कथं परिहारो भवति इत्यपि इदानीं युष्माभिः प्रष्टव्यम्। सत्त्वेन प्रतीयमानत्वं ब्रह्मणि नास्ति, तस्मात् नातिव्याप्तिः इति खलु वक्तव्यम्। सत्त्वेन प्रतीयमानत्वं ब्रह्मणि नास्ति, तस्मात् नातिव्याप्तिः एवं खलु वक्तव्यं। यद्यपि प्रमाणसिद्धभिन्नत्वं निर्धर्मके ब्रह्मणि अस्ति, तथापि सत्त्वेन प्रतीयमानत्वं नास्ति, अतः दोषो नास्ति इति वक्तव्यम्। तदा अस्माकं शङ्का भवति, सत्त्वेन प्रतीयमानत्वम् इति ब्रह्मणा न भवति वा? यदि ब्रह्मणः सत्त्वेन प्रतीयमानत्वं न भवति तर्हि पक्षतावच्छेदकविशेषणानां चर्चा पुनः कर्तव्या भवति। पक्षतावच्छेदकविशेषणानि त्रीणि उक्तानि,
ब्रह्म प्रमा अतिरिक्त अबाध्यत्वे सति सत्त्वेन प्रतीयमानत्वे सति चिद्भिन्नत्वम् इति। तत्र चिद्भिन्नत्वम् इति दलं किमर्थं निवेशितं? ब्रह्म प्रमा अतिरिक्त अबाध्यत्वं सत्त्वेन प्रतीयमानत्वम् इति एतद्वयं ब्रह्मण्यपि भवति। तस्मात् ब्रह्मणोऽपि पक्षे प्रवेशः स्यात्। तद्वारणाय चिद्भिन्नत्वं निवेशनीयं। चिद्भिन्नत्वं ब्रह्मणि न भवति, ब्रह्मणः स्वयं चिद्रूपत्वात्। इयं खलु चर्चा कृता। चिद्भिन्नत्वनिवेशः कदा सार्थको भवति? सत्त्वेन प्रतीयमानत्वं ब्रह्मणि अस्ति चेदेव खलु। इदानीं सत्त्वेन प्रतीयमानत्वं ब्रह्मणि नास्ति इति कृत्वा एव अत्र अतिव्याप्तिवारणं कर्तव्यं चेत् तत्र परस्परविरोधो जातः इति। तदा वक्तव्यं तथा न। अत्र आशयस्तु इदानीं भामतीकाररीत्या चिन्त्यते इति अस्माभिः पूर्वमेव उक्तं। भामतीकारमतरीत्या इदानीम् अतिव्याप्तिवारणमेव विवक्षितं। भामतीकाररीत्या अतिव्याप्तिवारणं विवक्षितं। भामतीकाराणां मतं कथमस्ति? निर्धर्मके ब्रह्मणि ज्ञानविषयत्वरूपधर्मो नास्ति इति भामतीकाराणां मतं। तथा च सत्त्वेन प्रतीयमानत्वं ब्रह्मणि न भवति। सत्त्वेन प्रतीयमानत्वं नाम किं? सत्त्वप्रकारकप्रतीतिविशेष्यत्वम् इत्यर्थः। इदमेव सत्त्वेन प्रतीयमानत्वं। सत्त्वप्रकारकप्रतीतिविषयत्वं ज्ञानविषयत्वमेव खलु। तन्निर्धर्मके ब्रह्मणि नास्ति इति सुलभम् अतिव्याप्तिवारणं। भामतीकाररीत्या अतिव्याप्तिवारणं सुलभमस्ति। तथा च इदानीं पक्षतावच्छेदकविशेषणस्य का गतिः इत्युक्ते सत्त्वेन प्रतीयमानत्वम् इदानीं ब्रह्मणि अस्ति वा न वा इत्युक्ते भामतीकाररीत्या नास्त्येव। तर्हि भामतीकाररीत्या यदा पक्षतावच्छेदकविशेषणं परिष्कर्तव्यं तर्हि सत्त्वेन प्रतीयमानत्वम् इति निवेशेनैव ब्रह्मणि अतिप्रसक्तिः वारयितुं शक्यते। ब्रह्मणः पक्षात् बहिर्भावस्तु सिद्धः खलु इत्युक्ते सत्यं, सत्यमेव। तथा च भामतीकारः यदि अनुमानप्रयोगं कुर्यात् स्वमतरीत्या तर्हि तद् चिद्भिन्नत्वं मास्तु इति कल्पयितुं शक्यते। अथवा स्वपरमतरीत्या साधारणेन वक्तव्यं खलु। तर्हि चिद्भिन्नत्वम् अस्तु, परं परसाधारण्येन वक्तव्यं, स्वपरसाधारण्येन वक्तव्यं। तद्विषये किञ्चित् आलोचनीयं, पश्यामः। एवञ्च भामतीकाररीत्या इदं तु तथैव। भामतीकाररीत्या सत्त्वेन प्रतीयमानत्वं ब्रह्मणो नास्ति। तदनुसारेण अत्र वारणं कृतम्। अत्राप्यसति निर्धर्मके ब्रह्मणि च अतिव्याप्तिवारणाय सत्त्वेन प्रतीयमानत्वं विशेषणं देयम् इति उक्तम्। तयोः सत्त्वप्रकारकप्रतीतिविषयत्वाभावात् तयोः ब्रह्मणः असतश्च सत्त्वप्रकारकप्रतीतिविषयत्वं नास्ति। कस्य मते? यः एवं प्रश्नं करोति तस्य मते, भामतीकारमते। अन्येषां रीत्या अतिव्याप्तिरपि नास्ति, परिहारोऽपि न आवश्यकः। अत एव सद्विविक्तत्वम् इत्यत्र सत्त्वं सत्ताजात्यधिकरणत्वं वा अबाध्यत्वं वा ब्रह्मरूपत्वं वा आद्ये घटादौ आविद्यकजाते स्वया अभ्युपगमेन असंभवः। द्वितीये बाध्यत्वरूपमिथ्यात्वपर्यवसानं, तृतीये सिद्धसाधनमिति निरस्तम् अनभ्युपगमादेव इति। अत एव इत्युक्ते यतः अस्माभिः सत्त्वं नाम किम् इति निर्वचनं कृतं खलु इदानीम्। अत एव भवता ये पक्षाः विकल्पिताः ते सर्वे निरस्ताः इत्यर्थः। एवञ्च इदम् अवगन्तव्यं, न्यायामृतकारेण अत्र विकल्पकृतः अस्ति। किमिदं सद्विविक्तत्वं? सद्विविक्तत्वे रूपमिथ्यात्वलक्षणे निवेशितं सत्त्वं किम् इति पृष्ट्वा तैः त्रेधा विकल्पकृतः अस्ति। किमिदं सत्त्वं? सत्ताजातिमत्वं सत्त्वम् उच्यते वा इति। सत्ताजात्यधिकरणत्वं सत्त्वम् इत्युच्यते वा, अथवा अबाध्यत्वं सत्त्वम् इत्युच्यते वा, ब्रह्मरूपत्वं सत्त्वम् इत्युच्यते वा? त्रेधा विकल्पः कृतः। विकल्पं कृत्वा च दूषणमपि कृतं। किम्? आद्ये इत्युक्ते सत्त्वं नाम सत्ताजातिमत्वं सत्त्वम् इति उच्यते। तर्हि घटादौ आविद्यकजाते स्वया अभ्युपगमेन असंभवः। घटादौ सत्ताजातिर्नास्ति वा? अस्ति। तत्र अद्वैतिनां को विरोधः? घटे सत्ताजातिरस्ति इत्युक्ते अद्वैतिनां तत्र कोऽपि विरोधो नास्ति। सत्ताजातिः इति काचन जातिः अस्तु नाम। तत्र जातिः नाङ्गीक्रियते इति कश्चन सम्प्रदायः अस्ति अद्वैतशास्त्रे। जातिः नाङ्गीक्रियते, अङ्गीक्रियतां वा भवतु, नाङ्गीक्रियते चेत् मास्तु।
अङ्गीक्रियते चेदपि आविद्यका जातिः काचन अङ्गीक्रियते अविद्या कृता काचन जातिः अङ्गीक्रियते इत्येव अस्तु तथापि घटादौ अतएव उक्तं पूर्वपक्षिणा आद्ये घटादौ आविद्यकजातेः त्वया अभ्युपगमेन आविद्यका सत्ता जातिः घटे अस्ति इति अद्वैतिना अङ्गीकृतमस्ति तस्मात् सत्ता जाति मत्वमेव अस्ति तस्मात् घटादीनां सत्त्वमस्ति सत्ता जाति मत्वरूपं सत्त्वमस्ति तस्मात् सद् विविक्तत्वं न भवति सत् इत्युक्ते किं सत्ता जातिमत् इत्यर्थो लभ्यते यदि सत्त्वं नाम सत्ता जातिः सत्त्वं नाम सत्ता जातिः तर्हि सत् नाम किं सत्ता जातिमत् तर्हि सत्ता जातिमत् भिन्नत्वं घटे न लभ्यते सत्ता जातिमत्वमेव वर्तते इति कृत्वा लक्षणसमन्वयो न स्यात् इति दोषः उक्तः अनन्तरं सत्त्वं नाम किम् अबाध्यत्वं वा इति द्वितीयः पक्षः द्वितीये बाध्यत्वरूपमिथ्यात्वपर्यवसानम् इति अबाध्यत्वं सत्त्वं तर्हि सत् इत्युक्ते किम् अबाध्यं सत्त्वं नाम अबाध्यत्वं सत् नाम अबाध्यं सद्विविक्तत्वं नाम अबाध्य भिन्नं भिन्नत्वं अबाध्य भिन्ने किमस्ति बाध्यत्वमस्ति एवञ्च बाध्यत्वरूपमिथ्यात्वे पर्यवसानं बाध्यत्वरूपमिथ्यात्वं नाम तृतीयमिथ्यात्वम् अथवा द्वितीयमिथ्यात्वम् इदमेव बाध्यत्वरूपं मिथ्यात्वं बाध्यत्वरूपमिथ्यात्वे पर्यवसानम् अथवा इदमपि प्रष्टुं शक्यते अबाध्यत्वं तद् इदमेव अबाध्यत्वं प्रथमलक्षणेपि प्रविष्टम् अतः वैलक्षण्यं नास्ति इत्यपि वक्तुं शक्यते द्वितीये बाध्यत्वरूपमिथ्यात्वपर्यवसानं तृतीये सिद्धसाधनं तृतीयं किं ब्रह्मरूपत्वं वा इति सत्त्वं नाम ब्रह्मरूपत्वं तर्हि सत् किं ब्रह्मरूपं ब्रह्मरूपं नाम ब्रह्म इत्यर्थः तर्हि सद्विविक्तत्वं नाम किं ब्रह्मभिन्नत्वम् इत्यायाति प्रपञ्चः ब्रह्मभिन्नः दृश्यत्वादिति साध्यते चेत् ब्रह्मभिन्नः भवतु इति पूर्वपक्षिणः विरुद्धं नास्ति पूर्वपक्षिणां विरोधः कर्तव्यः खलु विरुद्धं किमपि नोक्तं स्यात् इदानीं विरुद्धं वक्तुमेव वयं ते स्थिताः अन्यथा सिद्धसाधनं भवति अतः एते पक्षाः पूर्वपक्षिणा विकल्पिताः इदानीं न्यायामृतकारेण तत्सर्वं निरस्तम् अनभ्युपगमादेव सत्त्वं नाम किम् इति अस्माभिः विवक्षितम् उक्तमेव अस्ति तस्मात् इदं सर्वं न प्रश्नव्यं सदसद्विलक्षणत्वपक्षोक्तयुक्तैश्च अत्र अनुसन्धेयाः सदसद्विलक्षणत्वपक्षे उक्ताः केचन प्रश्नाः अत्रापि कर्तुं शक्यन्ते समाधानानि च तत्र यथा उक्तानि तथैव दातव्यानि इति अवशिष्टं तु दृष्टान्तसिद्धौ वक्ष्यामः अस्मिन् विषये किञ्चित् अवशिष्टमस्ति तद् दृष्टान्तसिद्धौ अग्रिमं प्रकरणमस्ति अग्रे तत्र निरूपयिष्यामः इति प्रतिज्ञा कृता इति अद्वैतसिद्धौ मिथ्यात्वनिरुक्तिः एतावत्पर्यन्तम् एकं प्रकरणं समाप्तम् एकमेव प्रकरणं मिथ्यात्वनिरुक्तिः मिथ्यात्वस्वरूपम् एतावता परिष्कृत्य पञ्चथा स्वरूपं प्रदर्शितमस्ति अत्र मिथ्यात्वस्य स्वरूपं पञ्चस्वरूपमेव वर्तते इति न केनापि न चिन्तनीयं बहुविधं स्वरूपं मिथ्यात्वस्य लक्षणं मिथ्यात्वस्य किं लक्षणम् इति पृष्टे इमान्येव पञ्चलक्षणानि इति न तथा किमपि नास्ति बहुविधानि लक्षणानि मिथ्यात्वस्य लक्षणानि वक्तुं शक्यानि परन्तु विशेषस्तु कः साध्यत्वेन निवेशयितुं योग्यं मिथ्यात्वलक्षणं किम् इति पृष्टे सर्वमपि लक्षणं साध्यत्वेन निवेशयितुं योग्यं न साध्यत्वेन निवेशनीयं चेत् सिद्धसाधनादिकं यथा न स्यात् मिथ्यात्वविरोधि सत्यत्वविरोधि मिथ्यात्वं यथा सिद्ध्येत् तथा स्वरूपं तत्र निर्वक्तव्यं तदपि स्वरूपं पञ्चविधमेव इति तु नास्ति पञ्चविधं स्वरूपं किमर्थम् आदौ तर्हि विवृतम् अस्य किं प्राधान्यम् इत्युक्ते किमपि नास्ति न्यायामृतकारेण इमानि स्वरूपाणि उक्त्वा लक्षणानि उक्त्वा दूषितानि तानि तत्र दूषणम् उद्धृत्य परिष्कृत्य स्थापितानि तावदेव स्वयं च सिद्धिकारः अग्रे मिथ्यात्वे विशेषानुमानानि इत्येकं प्रकरणमस्ति तत्र अनेकविधानि साध्यानि निर्दिश्यन्ते तत्सर्वं मिथ्यात्वस्वरूपमेव तस्य
साध्यत्वेन निर्देशे मिथ्यात्वं सिद्ध्यत्येव बहूनि अनुमानानि प्रदर्शितानि मिथ्यात्वे विशेषानुमानानि इत्यस्मिन् प्रकरणे अतः एतावन्त्येव स्वरूपाणि अत्र साध्यत्वेन निवेशयितुं शक्यानि इति तु नास्ति इति ज्ञातव्यम्। इतः परम् अग्रिमं प्रकरणं मिथ्यात्वोपपत्तिः इति उच्यते। अत्र मिथ्यात्वसामान्योपपत्तिः इत्यपि कुत्रचित् शीर्षकं दीयते। तत् केन अभिप्रायेण इत्युक्ते मिथ्यात्वसामान्यं नाम मिथ्यात्वलक्षणं मिथ्यात्वस्य यत्किमपि स्वरूपं भवतु सर्वसाधारणः कश्चन दोषः आक्षिप्यते। मिथ्यात्वसामान्यस्य विषये काचन अनुपपत्तिः प्रदर्श्यते तस्य खण्डनपूर्वकम् उपपत्तिश्च उच्यते इति अभिप्रायः। किं तद्दूषणम् इत्युक्ते मिथ्यात्वं मिथ्या न वा इति प्रश्नः क्रियते। प्रपञ्चस्य मिथ्यात्वं भवता साध्यते, प्रपञ्चो मिथ्या इति साध्यते, तर्हि प्रपञ्चे मिथ्यात्वम् अस्ति। इदं मिथ्यात्वं मिथ्या वा सत्यं वा इति प्रश्नः। सामान्यः प्रश्नो नास्ति। ननु उक्तमिथ्यात्वस्य मिथ्यात्वे मिथ्यात्वं मिथ्या वा सत्यं वा तदपि प्रष्टव्यं खलु। मिथ्यात्वं यदि मिथ्या तर्हि प्रपञ्चः सत्यः। एवं खलु, मया अनृतम् इति यदुक्तं तद् अनृतम् इत्युक्ते मया उक्तं सत्यम् इति आगच्छति। एवञ्च मिथ्यात्वं यदि मिथ्या तर्हि प्रपञ्चः सत्यः। कुतः एवम् उच्यते इत्युक्ते काचन व्याप्तिः प्रदर्श्यते। एकस्मिन् धर्मिणि प्रसक्तयोः विरुद्धधर्मयोः एकमिथ्यात्वे अपरसत्यत्वनियमात्। एकस्मिन् धर्मिणि प्रसक्तयोर्विरुद्धधर्मयोर्मध्ये द्वौ धर्मौ विरुद्धधर्मौ प्रसक्तौ तयोर्मध्ये एकस्य मिथ्यात्वे अपरस्य सत्यत्वं भवति। द्वयोर्मध्ये एकं स्वीकर्तव्यं खलु इति समन्वयं कुर्मः। इयम् एका व्याप्तिः। एकस्मिन् धर्मिणि इदानीं प्रपञ्चे इति स्वीकुर्मः। प्रपञ्चे द्वयं प्रसक्तं, मिथ्यात्वं सत्यत्वम्। अद्वैतपक्षतः मिथ्यात्वं प्रसक्तं, द्वैतीपक्षतः सत्यत्वं प्रसक्तं। तर्हि एकस्मिन् प्रपञ्चे एकस्मिन् धर्मिणि प्रपञ्चे प्रसक्तयोः विरुद्धधर्मयोः मिथ्यात्वसत्यत्वयोः मध्ये एकस्य मिथ्यात्वे मिथ्यात्वस्य मिथ्यात्वे अपरस्य सत्यत्वनियमात् अपरस्य सत्यत्वस्य सत्यत्वस्य सत्यत्वं स्यात्। सत्यत्वस्य सत्यत्वं स्यात् इति न, सत्यत्वस्य अधिकसत्तागत्वं स्यात् इत्यर्थः। तात्विकत्वं स्यात् इति। यदि प्रपञ्चे प्रसक्तं मिथ्यात्वं सत्यत्वम् इति धर्मद्वयं, तत्र मिथ्यात्वं यदि मिथ्या तर्हि सत्यत्वं मिथ्यात्वापेक्षया अधिकसत्तागं भवति इत्यर्थः। पारमार्थिकं भवति इत्याशयः। प्रपञ्चे पारमार्थिकं सत्यत्वं मया अङ्गीक्रियते इत्येव भवता उक्तं स्यात्। मिथ्यात्वं यदि मिथ्या इति उच्यते। एवञ्च नियमस्य अयम् अर्थः वक्तव्यः। एकस्मिन् धर्मिणि प्रसक्तयोर्विरुद्धयोर्धर्मयोः एकमिथ्यात्वे अपरसत्यत्वनियमात् अपरस्य अधिकसत्ताकत्वनियमात् इत्यर्थः। अत्र कश्चन विशेषः उक्तः अस्ति ब्रह्मानन्दीये। तत् मास्तु युष्माकं मया तु यतः तदुच्यते चेत् किञ्चित् विशिष्य वक्तव्यम्। एकमिथ्यात्वे अपरसत्यत्वं यत् मिथ्या तद्भिन्नं सत्यमित्यर्थो न, तदा तयोर्मध्ये अन्यतरत् सत्यमित्यर्थः इति कश्चन विशेषः उक्तः। भवतु तद् इदानीं मास्तु, यतः अस्माकं विचारस्य धारा गच्छति। सामान्यतस्तु अर्थः गृहीतः। एवञ्च मिथ्यात्वस्य मिथ्यात्वं यदि स्वीक्रियते तर्हि दोषस्तु स्पष्टः। अस्तु, तर्हि मिथ्यात्वं सत्यम् इति स्वीकुर्मः। प्रपञ्चः मिथ्या, प्रपञ्चे मिथ्यात्वम् अस्ति, मिथ्यात्वं तु सत्यमेव। मिथ्यात्वस्य तु मिथ्यात्वं न, मिथ्यात्वस्य सत्यत्वमेव इति यदि स्वीक्रियते तर्हि किं भवति? मिथ्यात्वसत्यत्वे च तद्वदेव प्रपञ्चसत्यत्वापत्तेः। मिथ्यात्वस्य सत्यत्वे तद्वदेव प्रपञ्चस्यापि सत्यत्वं स्यात्। अस्य कः अर्थः?
प्रपञ्चस्य मिथ्यात्वं दृश्यं वा न वा? दृश्यत्वं हेतुः, दृश्यत्वं ज्ञानविषयत्वं सामान्यतः स्वीक्रियताम्। प्रपञ्चस्य मिथ्यात्वं मिथ्यात्वे दृश्यत्व हेतुरस्ति न वा इति प्रष्टव्यम्। भवदीय मिथ्यात्वानुमाने यः हेतुः प्रयुज्यते सः हेतुः प्रपञ्चस्य मिथ्यात्वे अस्ति वा न वा? अस्ति। दृश्यत्वं मिथ्यात्वे अस्ति। मिथ्यात्वं ज्ञानस्य विषयो भवति खलु, मिथ्यात्वं ज्ञातुं शक्यते खलु, तर्हि मिथ्यात्वे दृश्यत्वरूपो हेतुरस्ति। परन्तु मिथ्यात्वस्य मिथ्यात्वं नास्ति। तर्हि सत्येपि दृश्यत्व हेतुरस्ति चेत् दृश्यत्व हेतुः प्रपञ्चस्य मिथ्यात्वे वर्तते, परन्तु मिथ्यात्वस्य मिथ्यात्वं साधयितुं सः हेतुः न प्रभवति। तर्हि व्यभिचारी हेतुः इत्यर्थः। मिथ्यात्वाभाववति मिथ्यात्वे दृश्यत्वमस्ति। यतः मिथ्यात्वस्य मिथ्यात्वं नास्ति खलु, मिथ्यात्वस्य सत्यत्वम् इति पक्षस्तिष्ठति। तर्हि मिथ्यात्वरूपसाध्याभाववति मिथ्यात्वे दृश्यत्वरूपो हेतुरस्ति इति कृत्वा व्यभिचारी अयं हेतुः सञ्जातः। व्यभिचारिणा च हेतुना साध्यं साधयितुं न शक्यते, तस्मात् प्रपञ्चस्यापि तद्वदेव सत्यत्वम् आपद्येत। तदेव उक्तं मिथ्यात्वस्य मिथ्यात्वे प्रपञ्च सत्यत्वानुपपत्तेः प्रपञ्च सत्यत्वानुपपत्तेः सत्यत्वापत्तेः सत्यं सत्यत्वापत्तेः अत्र दोषेण लिखितम्। यतः सत्यत्वानुपपत्तेः इत्युक्ते व्याख्यानम् अन्यथा कर्तव्यं भविष्यति। सत्यत्वापत्तेः तदेव समीचीनपाठः, अत्र मम पुस्तके दोषेण लिखितम्। अस्तु, एतावता प्रश्नः समाप्तः। एवञ्च किं पृष्टमस्ति? प्रपञ्चस्य मिथ्यात्वं मिथ्या वा सत्यं वा? मिथ्या इत्युच्यते चेदपि क्लेशः, सत्यम् इत्युच्यते चेदपि क्लेशः। सिद्धान्तिना किं स्वीक्रियते इत्युक्ते सिद्धान्तिनां कोऽपि सन्देहो नास्ति, मिथ्यात्वं मिथ्यैव। यतोहि ब्रह्म भिन्नं चेत् मिथ्या इत्येव वक्तव्यम्। मिथ्यात्वं मिथ्यैव। तर्हि पूर्वपक्षिणा पृष्टस्तु प्रश्नः वारणीयः। पूर्वपक्षिणा कः प्रश्नः पृष्टः? एकस्मिन् धर्मिणि प्रसक्तयोः विरुद्धयोर्धर्मयोः एकस्य मिथ्यात्वे अपरस्य अधिकसत्ताकत्वं भवति इत्युक्तम्। तत्र सिद्धान्तिना किं क्रियते? इयं व्याप्तिः समीचीना नास्ति, सा परिष्कर्तव्या। सर्वत्र एवम् इति न मन्तव्यं। कुत्रचिदेव एवं भवति, कुत्रचित् अन्यथापि दृश्यते। तर्हि किं तत्र नियामकम् इति उच्यते। तत्र हि विरुद्धयोर्धर्मयोरेकमिथ्यात्वे अपरसत्यत्वं यत्र मिथ्यात्वावच्छेदकम् उभयवृत्ति न भवेत्। यथा परस्पर विरहरूपयोः रजतत्व तदभावयोः शुक्तौ, यथा वा परस्पर विरह व्यापकयोः रजत भिन्नत्व रजतत्वयोः तत्रैव। तत्र निषेध्यतावच्छेदक भेद नियमात् प्रकृते तु निषेध्यतावच्छेदकम् एकमेव दृश्यत्वादि। किं समाधानम् उक्तम्? इदं समाधानं वस्तुगत्या अस्माकं नूतनं न, द्वितीय मिथ्यात्वलक्षणे चिन्तितमेव इदं समाधानम्। आचार्येण किमुच्यते? एकस्मिन् धर्मिणि प्रसक्तयोर्द्वयोर्विरुद्धधर्मयोः एकस्य मिथ्यात्वे अपरस्य अधिकसत्ताकत्वम् इति सर्वत्र न भवति। कुत्र भवति कुत्र न भवति इत्युक्ते निषेध्यतावच्छेदकं यत्र भिन्नं भिन्नं वर्तते। द्वयोः विरुद्धधर्मयोः निषेधः कर्तव्यः खलु। निषेधे कर्तव्ये एकैकस्यापि धर्मस्य निषेधः एकैकेन निषेध्यतावच्छेदकेन क्रियते। भिन्न भिन्न निषेध्यतावच्छेदकमादाय यदि निषेधः क्रियते तत्र एकस्य निषेधे अपरस्य सत्यत्वम् अधिकसत्ताकत्वम् इति नियमो भवति। एकमेव निषेध्यतावच्छेदकमादाय उभयोरपि यदा निषेधः क्रियते तदा एकनिषेधे अपरसत्यत्वम् इति तु नियमो न भवति इति उच्यते। इदं तत्रैव प्रदर्शितं। तत्र स्वाप्निक गज तदभावस्थले गजोपि दृष्टः गजाभावोपि दृष्टः। इदानीं स्वाप्निकत्वेनैव हेतुना गजोपि निषिध्यते गजाभावोपि निषिध्यते। इदानीं गजाभावो निषिध्यते इति कृत्वा गजस्य सत्यत्वं नागच्छति। कुतः नागच्छति इत्युक्ते एकस्मिन्नेव आत्मनि
प्रसक्तयोर्द्वयोर्धर्मयोः गजतदभावयोः विरुद्धधर्मयोः एकस्य मिथ्यात्वे गजाभावो मिथ्या इति कृत्वा गजः सत्यो भवति वा? किमर्थं न भवति? निषेध्यतावच्छेदकम् एकमस्ति, स्वाप्निकत्वम् इति। एवञ्च निषेध्यतावच्छेदकम् उभयोरपि निषेधे इत्युक्ते गजाभावत्वेन निषिध्यते, गजः गजत्वेन निषिध्यते इति नास्ति। उत्थानदशायां स्वप्ने किमर्थं गजाभावो नास्ति इत्युक्ते गजाभावत्वेन रूपेण गजाभावस्य निषेधः, गजस्य गजत्वेन रूपेण निषेधः इति नास्ति। स्वप्नः इति कृत्वा एव उभयमपि नास्ति इति उच्यते। तस्मात् एकेन निषेध्यतावच्छेदकेन यदा निषेधः क्रियते तदा एकस्य निषेधे अपरस्य सत्यत्वम् इति न आगच्छति। किन्तु कुत्र आगच्छति तथा? यदा निषेध्यतावच्छेदकं भिन्नं भिन्नं भवति तदा आगच्छति, तत् प्रदर्श्यते। तत्र हि विरुद्धयोर्धर्मयोः एकमिथ्यात्वे अपरसत्यत्वं यत्र मिथ्यात्वावच्छेदकम् उभयवृत्ति न भवेत्। उभयवृत्ति न भवेत् इत्युक्ते प्रत्येकं प्रत्येकं भवेत् इत्यर्थः। किं मिथ्यात्वावच्छेदकं? मिथ्यात्वावच्छेदकं नाम किं? निषेध्यतावच्छेदकम् इत्यर्थः। निषेध्यतावच्छेदकम् इत्यर्थः। अथवा प्रतिपन्नोपाधौ प्रतियोगितावच्छेदकम् इत्यर्थः। त्रैकालिकनिषेधप्रतियोगितावच्छेदकम्। मिथ्यात्वं नाम किं? प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् इति स्वीक्रियताम्। तर्हि मिथ्यात्वावच्छेदकं नाम किं? प्रतियोगितावच्छेदकम् इत्यर्थः। एवं सारल्येन यदा द्रष्टव्यं निषेध्यतावच्छेदकम् इति स्वीक्रियताम्। मिथ्यात्वावच्छेदकं निषेध्यतावच्छेदकम्। यथा अवगतं खलु? तत्र हि विरुद्धयोर्धर्मयोः एकमिथ्यात्वे अपरसत्यत्वं यत्र यत्र निषेध्यतावच्छेदकम् उभयवृत्ति न भवति इत्युक्ते प्रत्येकवृत्ति पृथक् पृथक् भवति, तत्रैव विरुद्धयोर्धर्मयोः एकमिथ्यात्वे अपरस्य सत्यत्वम् इति। कुत्र? उदाहरणं दीयते। यथा परस्परविरहरूपयोः रजतत्व तदभावयोः इति। रजतत्वं तदभावश्च परस्परविरहरूपौ धर्मौ। रजतत्वाभावाभावः रजतत्वम्, एवं रूपेण परस्परविरहरूपत्वम् अस्ति अनयोः। रजतत्वस्य अभावः रजतत्वाभावः, रजतत्वाभावस्य अभावः रजतत्वम्, परस्परविरहरूपत्वम् अस्ति तयोर्धर्मयोः। कयोः? रजतत्व तदभावयोः। शुक्तौ पश्यन्तु, एकस्मिन् धर्मिणि शुक्तौ शुक्तिपदार्थे विरुद्धौ द्वौ धर्मौ प्रसक्तौ रजतत्वं तदभावश्च। शुक्तौ रजतत्वं प्रसक्तं, रजतत्वाभावश्च प्रसक्तः। तत्र एकस्य निषेधे रजतत्वाभावो नास्ति इत्युक्ते रजतत्वम् अस्ति इत्यर्थः। रजतत्वं नास्ति इत्युक्ते रजतत्वाभावो वर्तते इत्यर्थः। लभ्यते खलु? कुतः एवम् इत्युक्ते रजतत्वस्य रजतत्वाभावस्य च एकेन निषेध्यतावच्छेदकेन निषेधो न क्रियते, किन्तु रजतत्वं रजतत्वत्वेन निषिध्यते, रजतत्वाभावः रजतत्वाभावत्वेन निषिध्यते। रजतत्वस्य निषेधे कर्तव्ये रजतत्वत्वं निषेध्यतावच्छेदकम्। रजतत्वत्वेन रजतं नास्ति, रजतत्वत्वं निषेध्यतावच्छेदकम्। रजतत्वाभावस्य निषेधे कर्तव्ये रजतत्वाभावत्वं निषेध्यतावच्छेदकम् इति प्रत्येकं निषेध्यतावच्छेदकद्वयमस्ति एकं स्थलं। यथा वा परस्परविरहव्यापकयोः रजतत्वयोः तत्रैव द्वौ धर्मौ, रजतभिन्नत्वं रजतत्वम् इति द्वौ धर्मौ, तयोः परस्परविरहरूपत्वं नास्ति, किन्तु परस्परविरहव्यापकत्वं। परस्परविरहव्यापकत्वम् इति कथं योजनीयम् इति तु प्रथममिथ्यात्वलक्षणनिरूपणकाले पठितमस्ति। परस्परविरहव्यापकत्वं, परस्परविरहः व्याप्यः, एतद्धर्मद्वयं व्यापकम् इति यथा भवति तथा व्याप्तिर्वक्तव्या। कयोः? पश्यतु, परस्परविरहव्यापकयोः रजतभिन्नत्व रजतत्वयोः द्वौ धर्मौ कौ? एकं रजतभिन्नत्वम्, अपरं रजतत्वम्।
व्याप्तिं पश्यामः। यत्र यत्र रजतत्वाभावः घटादौ तत्र रजतभिन्नत्वं व्याप्तिरस्ति। यत्र यत्र रजतत्वाभावः रजतभिन्ने सर्वत्र तत्र रजतभिन्नत्वमस्ति। यत्र यत्र रजतभिन्नत्वाभावः रजते तत्र रजतत्वमस्ति। इत्येवं रजतत्व रजतभिन्नत्वयोः किमस्ति परस्परविरहव्यापकत्वमस्ति। अनयोर्द्वयोः एकत्र प्रसक्तिर्जाता इति मन्यतां। शुक्तौ रजतत्वं प्रसक्तं रजतभिन्नत्वं च प्रसक्तं। तत्र एकस्य निषेधे अपरस्य अङ्गीकारः लभ्यते। शुक्तौ रजतत्वं नास्ति इत्युक्ते रजतभिन्नत्वम् अस्ति इत्यर्थः। रजतभिन्नत्वं नास्ति तर्हि रजतत्वम् अस्ति इत्यर्थः। अत्रापि निषेध्यतावच्छेदकम् एकं न, भिन्नं। रजतत्वं रजतत्वत्वेन निषिध्यते, रजतभिन्नत्वं रजतभिन्नत्वत्वेन निषिध्यते। रजतभिन्नत्वत्वम् इति न वक्तव्यं, रजतभिन्नत्वं नाम रजतभेदः। तस्मात् रजतभेदत्वं निषेध्यतावच्छेदकम् इति वक्तुं लाघवेन वक्तव्यम्। यतः रजतभिन्नत्वम् इत्यस्य रजतभेद इत्यर्थः। रजतभेदस्य निषेधे कर्तव्ये रजतभेदत्वं निषेध्यतावच्छेदकं भवति। अस्तु, एवञ्च एतावता किं लब्धं? यत्र विरुद्धयोर्धर्मयोः एकस्य निषेधे अपरस्य अङ्गीकारः इति कदा भवति? निषेध्यतावच्छेदकं पृथक् पृथक् अस्ति चेत् तत्र निषेध्यतावच्छेदकभेदनियमात्। प्रकृते तु निषेध्यतावच्छेदकम् एकमेव दृश्यत्वादि। पश्यन्तु, प्रपञ्चे प्रसक्तौ द्वौ धर्मौ मिथ्यात्वं सत्यत्वं च, तयोरुभयोरपि निषेधः दृश्यत्वेन रूपेणैव क्रियते। यद्यत् प्रपञ्चे प्रसक्तं सर्वस्यापि निषेधः एकेन रूपेण क्रियते, प्रपञ्चस्यैव निषेधः क्रियते दृश्यत्वेन रूपेण। तस्मात् एकमेव निषेध्यतावच्छेदकम् आदाय प्रपञ्चे प्रसक्तानां सर्वेषां धर्माणां निषेधः क्रियते इति कृत्वा एकनिषेध्यतावच्छेदकावच्छिन्नं निषेध्यतावच्छेदकग्रस्तमस्ति इदं। तस्मात् एकनिषेधे अपरसत्यत्वं नागच्छति इत्युक्तम्। यथा वा गोत्वाश्वत्वयोरेकस्मिन् गजे निषेधे गजत्वात्यन्ताभावव्याप्यत्वं निषेध्यतावच्छेदकम् उभयोस्तुल्यमिति न एकतर निषेधे अन्यतर सत्वं तद्वत् इति एकं दृष्टान्तं च ददाति अस्माकं कृते। यथा गोत्व अश्वत्वयोः एकस्मिन् गजे निषेधे कर्तव्ये, गजे कश्चित् गोत्व अश्वत्वयोः निषेधं करोति। अयं गजः, अत्र गोत्वं नास्ति अश्वत्वं नास्ति, गोत्वं प्रसक्तम्, एकस्य दृष्ट्या गोत्वं प्रसक्तम् अपरस्य दृष्ट्या अश्वत्वं प्रसक्तं। तादृशो गजः भोजनं विना अत्यन्तं कृशो जातः। अयं गौरे वा इति एकस्य भ्रमो जातः, अयम् अश्व एव इति अन्यस्य भ्रमो जातः इति मन्यताम्। तर्हि एकस्मिन् गजे गोत्वम् अश्वत्वं च प्रसक्तं, तयोरुभयोरपि निषेधः कर्तव्यः। केन रूपेण निषेधः क्रियते इत्युक्ते उच्यते यथा गोत्वाश्वत्वयोरेकस्मिन् गजे निषेधे गजत्वात्यन्ताभावव्याप्यत्वं निषेध्यतावच्छेदकम्। गजत्वात्यन्ताभावव्याप्यत्वं गजत्वात्यन्ताभावव्याप्यत्वं नाम किम्? इदानीं यत् गजत्वात्यन्ताभावः व्यापकः, गजत्वात्यन्ताभावव्याप्यत्वं कुत्र अस्ति? गोत्वे अश्वत्वे च अस्ति। यत्र यत्र गोत्वं तत्र गजत्वात्यन्ताभावः, यत्र अश्वत्वं तत्र गजत्वात्यन्ताभावः, यत्र घटत्वं तत्र गजत्वात्यन्ताभावः। गजभिन्ने सर्वत्र गजत्वात्यन्ताभावः व्याप्यत्व। गजभिन्नेषु पदार्थेषु विद्यमानाः सर्वेपि गजत्वात्यन्ताभावव्याप्या एव भवन्ति। एवञ्च लाघवेन किं क्रियते? गजत्वात्यन्ताभावव्याप्यत्वेन निषेधः क्रियते। गजत्वात्यन्ताभावव्याप्यत्वं निषेध्यतावच्छेदको धर्मः। अयं धर्मः कुत्र अस्ति? यथा गोत्वे अस्ति तथा अश्वत्वेपि अस्ति। गोत्वस्य गोत्वत्वेन रूपेण निषेधः, अश्वत्वस्य अश्वत्वत्वेन रूपेण निषेधः इति न। तत्र इतः परमपि अन्यस्य अन्या भ्रान्तिः स्यात् खलु तस्मिन् गजे। मास्तु भ्रान्तिः। गजत्वात्यन्ताभावव्याप्यत्वेन रूपेण एकेन धर्मेण
तत्र प्रसक्तानां सर्वेषां धर्माणां निषेधं कुर्मः इति यथा गोत्वाश्वत्वयोरेकस्मिन् गजे निषेधे गजत्वात्यन्ताभावव्याप्यत्वं निषेध्यतावच्छेदकम् उभयोस्तुल्यम् उभयसाधारणम् इति कृत्वा न एकतरनिषेधे अन्यतरसत्वं गोत्वं नास्ति इत्युक्ते अश्वत्वं भवति इति भवति वा अश्वत्वं नास्ति इत्युक्ते गोत्वं भवति इत्यपि नागच्छति तद्वत् इत्येवं भवता उद्भावितः दोषः अत्र नास्ति इति एतावता जातम् इतः परं तस्य अवशिष्टः कश्चन अंशः अस्ति तत् श्वः अद्य उपसंहरामि श्रीगुरुभ्यो नमः ओम तत्सत् स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते